अथ रामरक्षास्तोत्रम्। अतसि पुष्पसङ्काशं पीतवाससमुच्युतं ध्यात्वा वै पुण्डरीकाक्षं श्रीरामं विष्णुमव्ययं पातु वो हृदयं रामं श्रीकण्ठकण्ठमेव च नाभिं पातु मुखद्राता कठिं मे विश्वरक्षकः करौ दाशरथिः पातु पादौ मे विश्वरूपदृक् चक्षुषी पातु वै देवः सीतापतिरनुत्तमः शिखां मे पातु विश्वात्मा कर्णौ मे पातु कामदः पार्श्वयोस्तु सुरद्राता कालकोटिदुरासदः अनन्त सर्वदा पातो शरीरं विश्वनायकः जिह्वां मे पातु पापघ्नो लोकशिक्षाप्रवर्तकः राघवः पातु मे दन्तान् केशान् रक्षतु केशवः सक्थिनी पातु मे दत्त विजयो नाम विश्वरूपश्रुक् एतां रामबलोपेतां रक्षां यो वै पुमान् पठेत् सचिरायुसुखी विद्वान् लभते दिव्यसम्पदम् रक्षां करोतु भूतेभ्यः सदा रक्षतु वैष्णवी रामेति रामभद्रेति रामचन्द्रेति यः स्मरेत् विमुक्तः स नरः पापान् मुक्तिं प्राप्नोति शाश्वतीम् वसिष्ठेन इदं प्रोक्तं गुरवे विष्णुरूपिणे तदो मे ब्रह्मणः प्राप्तं मयोक्तं नारदं प्रति नारदेन तु भूलोके प्रापितं सुजनेष्विह सुप्त्वा वाथ गृहे वापि मार्गे गच्छति एव वा यः पठन्ति नरश्रेष्ठ ते ज्ञेयः पुण्यभागिनः इति पद्मपुराणोक्तं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।